ॐ नमो भगवते वासुदेवाय। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैसैरनभ्यर्थितानपि अर्थान् कामानजस्रं विदरसि पदमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्ध्वतिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसिदोलासं सुनासापुडम् गण्डोदन्मकराभकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रुवं वनमाल्यकारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममकारज्ञाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्गारिपङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदा मूर्तिं तवार्तिच्छिदम् पडन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणगदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसम् भवक्षेत्रप्राप्तौ करमभिजदे पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे घ्राणं श्रवणमभिदे चारुचरिते श्रीहरे नमः श्रीहरे नमः गो जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते दशकम् 57 प्रलम्भासुरवधम् रामसगक्वाभिदिने कामद भगवन् गदो भवान् विपिनं सूनोभिरभि गोपानां धेनुभिरभि संवृदोलसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरै सगबालै बाण्डीरकमागमो वडं क्रीडन् तावत्तावगनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्दमापेदे जानन्नप्यभिजानन्निबतेन समं निबद्धसौहार्दः वडनिकटे पडुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्कं बलभद्रगं भवत्कम् अपि त्वद्बलभीरुं दैत्यं त्वद्बलगदमन्यं मन्वमन्यथा भगवन् कल्पितविजेतृवकने समरे परयूदगं स्वदयितधरं श्रीदामान मददत्ता पराजितो भक्तदासदां प्रधयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविरिजितप्रलम्बो जगारतं दूरदो भवद्भीत्यां त्वद्दूरं गमयन्दं तं दृष्ट्वा कलिनीभिहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपा सखि बलोऽपि चकितोऽभूत् उच्चत्तया दैत्यतनो त्वन्मुखमालोक्य दूरदो रामः विगतवयो दृढमुष्ट्या भृशदुष्टं नपदि पृष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलितोर्युवयो शिरसि कृता पुष्पवृष्टिरमणगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारजयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते। थैंक यू।